पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम विश्वं शान्ति इदानीं अस्माकं विषयः गतवर्गे अस्माभिः तृतीया विभक्ति पर्यन्तं वयं दृष्टवन्तः। तत्र अपवर्गे तृतीया इति नियमपर्यन्तम् अस्माभिः दृष्टम्। पुनः वयम् अग्रे विषयम् अनुसरामः। तत्र अग्रिमः विषयः अस्ति चतुर्थी विभक्ति इति विषयः अस्ति। सम्प्रदानकारकम् इति विषयः। तत्र सम्प्रदानकारकम् इति कारकविषये तु वयं पूर्वमेव दृष्टवन्तः। तस्मिन् विषये वयं पूर्वं पठितवन्तः च। तत्र अस्माभिः तस्मिन् सन्दर्भे अस्माभिः उक्तमासीत् तत्र कारकविषये कर्मणायम् अभिप्रैति ससम्प्रदानम् इति भवन्तः तद् स्मरन्ति इति मन्ये। एकवारम् अहं तस्य प्रयत्नं करोमि। पुरातनं मम तद् दर्शितं मया। तस्य एकक्षणं भवन्तः सम्प्रदानकारकमिति अस्माभिः दृष्टं। तस्य मम हस्ते तस्य स्लैड् अस्ति। एकक्षणं मया द्रष्टव्यं भवति। एकक्षणं दर्शयति चेत् कदाचित् भवतां पुनः शीघ्रं स्मरणं भवति इति अहं पश्यामि। यस्, वयम् आरम्भदिनेषु अस्माकं वर्गे यद् दृष्टवन्तः तद् अहं स्क्रीन् शेर् करिष्यामि। तत्र एतदस्ति। इदानीं भवतः पुरतः दृश्यते। यदा सम्प्रदानस्य यदा वयम् आरम्भदिनेषु दृष्टवन्तः तस्य एवमस्ति। कर्मणा यम् अभिप्रेति ससम्प्रदानम् इति अस्माभिः चर्चितमासीत्। तत् पुनरेकवारं दर्शयामि। कर्मणा यम् अभिप्रेति ससम्प्रदानमिति तस्य सूत्रार्थः। तत्र एवमस्ति। कर्मणा सम्बद्धुं यम् अभिप्रेति अथवा इच्छति। तत्र कश्चन मुद्रणदोषः अस्ति। अभिप्रैति इति अस्ति। स सम्प्रदानं स्यात् इति तत्र सूत्रार्थः। तदनन्तरं तत्र तस्मिन् विषये कर्मणा सम्बन्धुं यम् अभिप्रैति अथवा इच्छति सः सम्प्रदानं स्यात् इति तस्य फलितार्थः। तदनन्तरं पुनः तत्र किमुक्तम् इति पश्यतु। देयद्रव्योद्देशं सम्प्रदानमिति तात्पर्यार्थः। यत्किमपि ददाति, यस्मै कस्मै अपि ददाति, तर्हि दानस्य कर्म भवति, दानक्रिया भवति। दानस्य कर्मणा इति तत्र उक्तमस्ति। दानस्य कर्मणा इति अर्थे। दानस्य कर्मणा इत्युक्ते अत्र कर्मशब्दस्य तत्र दानक्रियया इत्यर्थः। दानक्रिया
दानक्रियया वयं यत्किमपि तत्र तत्र किं भवति, यत्किमपि दातुम् इच्छामः, यस्मै कस्मै अपि दातुम् इच्छामः, तर्हि यस्मै कस्मै अपि वयं दानक्रियाद्वारा सम्बन्धुम् इच्छामः। यस्मै अपि किमपि दत्त्वा दानक्रियाद्वारा येन केनापि सह सम्बन्धुं वयम् इच्छामः। तदेव कर्मणा, तत्र दानस्य कर्मणा यम् अभिप्रैति इच्छति सः सम्प्रदानम् इति। तर्हि तत्र पश्यतु, तत्र उदाहरणमस्ति, एकं वाक्यं तत्र तस्मिन् समये एतत् मया विवृतमासीत्। पिता मोदकं बालाय ददाति इति एकं वाक्यं। तत्र पिता मोदकं बालाय ददाति इत्यत्र दा धात्वर्थः हस्तादौ स्थापनरूपं फलं तदनुकूलक्रिया च। तत्र किं किमस्ति, दानक्रियायाः पिता मोदकं बालाय ददाति, तत्र किं किमस्ति, तत्र तस्य दा धात्वर्थः हस्तादौ स्थापनरूपं फलं तदनुकूलक्रिया च इति एवमस्ति तस्य विवरणं। दानक्रियायाः आश्रयः, दानक्रियाश्रयः पिता, अत्र कर्ता। एकैकशब्दस्य अर्थात् पिता मोदकं बालाय ददाति इति अस्ति खलु वाक्यं। तर्हि पिता इति कर्ता। किमर्थं? दानक्रिया, क्रियाश्रयः, व्यापाराश्रयः कर्ता। फलं किमस्ति? स्थापनरूपं फलं कुत्र भवति? मोदके भवति। मोदके भवति। तर्हि तत्र एवमस्ति, मोदके अस्ति, अतः मोदकः कर्म, कर्मणा इत्युक्ते कर्मभूतेन तेन मोदकेन। अत्र अस्मिन् वाक्ये कर्म अस्ति मोदकं। तर्हि कर्मभूतेन तेन मोदकेन बालं सम्बन्धुम् अभिप्रैति, इच्छति। अभिप्रैति इत्युक्ते इच्छति इत्यर्थः। अभिप्रैति, अभि अनन्तरं प्र उपसर्गपूर्वक इणगतौ इति धातु, तस्मात् निष्पन्नः शब्दः अस्ति अभिप्रैति इति। अभिप्रैति इण धातुः अस्ति, उपसर्गबलेन अर्थस्य परिवर्तनं भवति, अन्यथा इणगतौ इति अस्ति। परन्तु अत्र अभि इति उपसर्गः, तदनन्तरं प्र इति उपसर्गः, अनन्तरं पुनः एति इति इण धातु। तर्हि अभिप्रैति इति इच्छति इति सामान्यर्थः। तर्हि यत्र कर्म अस्ति मोदकः, कर्ता अस्ति पिता, तर्हि अत्र किं भवति? कर्मभूतेन कर्मणा यमभिप्रैति इति अस्ति खलु। कर्मभूतं, कर्मभूतं किमस्ति? मोदकमस्ति। कर्मभूतेन तेन मोदकेन तत्र किं भवति? पिता कं सम्बन्धुमिच्छति? केन सह सम्बन्धः भवति? तत्र सम्बन्धुम् अभिप्रैति इति चेत् कर्मभूतेन मोदकेन बालं सम्बन्धुम् अभिप्रैति इति अस्ति। बालं सम्बन्धुम् अभिप्रैति इति तत्र तत्र विवरणमस्ति। बालम् अभिप्रेतुं कर्मभूतेन बालं सम्बन्धुम् अभिप्रैति इति अस्ति। तर्हि तत्र पश्यतु, अतः सः बालः सम्प्रदानं भवति। अतः सः बालः अत्र सम्प्रदानं भवति। कर्मभूतं वस्तु किमस्ति? तत्र कर्मभूतं वस्तु यम् अधिगच्छति, अर्थात् तस्य विवरणमस्ति, कर्मभूतं वस्तु यम् अधिगच्छति सः सम्प्रदानं भवति। अर्थात् यत्किमपि तत्र दानक्रिया भवति तद् यं प्रति गच्छति, यस्मै ददाति सः इत्यर्थः। कर्मभूतं वस्तु यम् अधिगच्छति तत् सम्प्रदानं भवति। तत्र एवमस्ति। तत्र पुनः एवमस्ति, अत्र कर्मभूतं वस्तु मोदकः बालकम् अधिगच्छति, बालकम् अधिगच्छति इति कृत्वा तत्र किं भवति? बालः सम्प्रदानं भवति इत्यर्थः। बालः अत्र सम्प्रदानं भवति इति तस्य आशयः। तर्हि पश्यतु, एतस्य कानिचन उदाहरणानि तस्मिन् सन्दर्भे वयम् इतोपि दृष्टवन्तः। केवलम् एकवारं स्मरणाय पश्यामः। पश्यतु, एतदस्ति, घण्टिकोपाध्यायः शिष्याय चपेटां ददाति इति एकम् उदाहरणम् अस्माभिः चर्चितं। तत्रापि एवमस्ति, दा धात्वर्थः तत्र किं भवति? संयोगरूपं फलं तदनुकूलव्यापारश्च। तत्र क्रियाश्रयः घण्टिकोपाध्यायः कर्ता, चपेटा नाम प्रसृतकरतलं, संयोगरूपं फलं चपेटायाम्, अतः चपेटा कर्म भवति। कर्मभूतया चपेटया कं सम्बन्धम् अभिप्रैति इति चेत्
तत्र अतः तत्र कर्मभूतया चपेटया शिष्यम् अपि सम्बन्धुम् इच्छति अभिप्रेति अतः शिष्यः सम्प्रदानम् इति। एवं वयं कानिचन उदाहरणानि चैत्रः रचकाय वस्त्रं ददाति इति, तदनन्तरं पुनः एतदपि दृष्टम् अस्माभिः, राजा विप्राय गां ददाति इति। एतत् सर्वं वयं दृष्टवन्तः। एतत् भवन्तः स्मरन्ति इति मन्ये। तर्हि एतावत् मनसि निधाय, एतत् मनसि स्थापयित्वा अस्माभिः एतत् प्रकरणं प्रति अस्माभिः गन्तव्यमस्ति। किं प्रकरणं? चतुर्थी विभक्ति इति। तत्र विभक्ति विवरणाय वयं किञ्चित् अग्रे वयं गच्छामः इदानीं। तत्र अग्रिमः विषयः चतुर्थी विभक्ति इति। तर्हि एतावत् मनसि स्थापयित्वा अस्माभिः एतत् द्रष्टव्यमस्ति। तर्हि अहं तत्र अपरम् इदानीम् अद्यतनविषयः एतद् भवति, चतुर्थी विभक्ति इति। तत्र वयं पश्यामः चतुर्थी विभक्ति इति। एतदेव तत्रापि एवमस्ति, यदा वयं पूर्वं दृष्टवन्तः तद्वदेव अत्रापि द्विधा तत्र विभक्ति भवति। किं भवति? एकं तु किं कारकचतुर्थी इति भवति, अपरा तु उपपदचतुर्थी इति भवति। एवं तत्र द्विधा भवति, कारकचतुर्थी अनन्तरम् उपपदचतुर्थी च इति चतुर्थी द्विविधा। यदा वयं तृतीयसन्दर्भेपि पठितवन्तः, तत्र त्रिप्रकारकं कृतवन्तः वयं। तत्र एवमस्ति, कारकतृतीया अनन्तरम् उपपदतृतीया अस्ति। परन्तु तत्र कारकतृतीया इति तत्र कर्तृकारकमपि भवति, करणकारकमपि भवति। तस्मात् तत्र त्रिधा विभज्यते, कर्तृकारकद्वितृतीया, करणकारकद्वितृतीया, अनन्तरम् उपपदतृतीया इति। अत्र तथा नास्ति। अत्र कारकचतुर्थी अनन्तरम् उपपदचतुर्थी चेति चतुर्थी द्विविधा तत्र एवमस्ति। यत् सम्प्रदानं भवति तस्मात् सम्प्रदानात् चतुर्थी भवति इति उक्तं। तद्वयं जानीमः, यत् सम्प्रदानं भवति तस्मात् चतुर्थी भवति इति। पूर्वमेव तद्वयं चर्चितवन्तः। तदनन्तरं पुनः अग्रे वयं गच्छामः। अनुक्ते सम्प्रदाने चतुर्थी विधायकं सूत्रम् एकं तत्र किमस्ति? चतुर्थी सम्प्रदाने इति। तत् किमर्थम् इत्युक्ते अत्रापि अनभिहिते इत्यस्य अधिकारः भवति। यदि चतुर्थी विभक्ति केनापि तत्र उच्यते चेत् पुनः चतुर्थी विभक्ति तत्र न भवति इति, तत्र अनभिहिते इति अधिकारः अत्रापि भवति। यदा वयं कर्मणि दृष्टवन्तः, कर्तरि दृष्टवन्तः, तद्वत् अत्रापि अस्ति। अनुक्ते सम्प्रदाने चतुर्थी विधायकं सूत्रं। कारणं कारकविभक्तिविधायकसूत्रं तत्र एवमस्ति, सम्प्रदानसंज्ञाविधायकानि सूत्राणि तु बहूनि सन्ति। उपपदचतुर्थी विधायकानि सूत्राणि अपि तत्र किं भवति? बहूनि सन्ति, अनेकानि सन्ति। तथापि तत्र किमस्ति? चतुर्थी विभक्तिविधायकं सूत्रं तु एकमेव अस्ति, तत्तु चतुर्थी सम्प्रदाने इति द्वितीय अध्यायस्य तृतीयपादस्य 13तमं सूत्रम् एकमेव। विभक्तिविधायकसूत्रं तु एकमेव भवति तत्र, तद् कुत्रापि वा भवतु। यदा तत्र कारकसूत्राणि कति कारकविधायकसूत्राणि भवन्ति चेदपि तत्र किं भवति? विभक्तिविधायकसूत्रं तु तत्र एकमेव भवति इत्यर्थः। तर्हि वयं तत्र एकैकं पश्यामः। तत्र कारकचतुर्थी कस्मिन् अर्थे तत्र चतुर्थी विभक्तेः प्रयोगः भवति इति। चतुर्थी विभक्ति कारकचतुर्थी अनन्तरम् उपपदचतुर्थी इति द्विधा भवति। तदनन्तरम् अग्रे गच्छामः। तत्र किमस्ति? एवमस्ति, कारकचतुर्थी इति प्रथमम् उदाहरणं पिता पुत्राय फलं ददाति इति अस्ति। तत्र प्रथमं वाक्यमस्ति। तत्र सूत्रं स्मरामः वयं, कर्मणा यम् अभिप्रैति स सम्प्रदानम् इति तत्र सूत्रं स्मरामः। दानस्य कर्मणा यम् अभिप्रैति स सम्प्रदानसंज्ञः स्यात् इति अस्ति। तत्र स्पष्टमस्ति, तत्र
अभिप्रेति इत्युक्ते प्रकर्षरूपेण अभिमुखं करोति इति अर्थः। तर्हि दानक्रिया भवति, दानक्रिया भवति। तत्र दानस्य कर्मणा तत्र या दानक्रिया भवति तत्र यत्किमपि कर्मपदं भवति तेन तत् कर्म कस्मै कम् अधिगच्छति तदर्थं तदनुसारं सम्प्रदानसंज्ञा भवति। पिता पुत्राय फलं ददाति, वाक्यं सरलं। यदा पूर्वोक्त उदाहरणानि मनसि निधाय वयम् अत्रापि समन्वयं कर्तुं प्रयत्नं कुर्मः। अत्र पिता कर्ता, अस्मिन् वाक्ये किमस्ति? पिता कर्ता अस्ति। किं ददाति पिता? फलं ददाति। तर्हि फलम् अत्र कर्म भवति। पिता कर्ता, फलं कर्म। फलं कर्म इति कर्मणा, तत्र फलं कर्म अस्ति, कर्मणा सम्बन्धुं पुत्रम् अभिप्रेति। तत्र कस्मै ददाति? तद् फलं कम् अधिगच्छति? फलं तु पुत्रम् अधिगच्छति। तस्मात् यम् अधिगच्छति तत् फलम् अर्थात् क्रिया कर्म तदनुसारं तत्र भवति। तर्हि कर्मणा सम्बन्धुं पुत्रम् अभिप्रेति, अतः पुत्रः सम्प्रदानम्। तस्मात् सम्प्रदानवाचकात् चतुर्थी सम्प्रदाने इति सूत्रेण चतुर्थी विभक्ति भवति इति अस्ति। यदा अष्टाध्यायी ग्रन्थेपि वयम् एकवारम् एतं सूत्रं पश्यामः, किमस्ति? चतुर्थी सम्प्रदाने इति वयं पश्यामः। तदनन्तरम् अग्रिमं विषयं प्रति वयं गच्छामः। पश्यतु, अत्र चतुर्थी सम्प्रदाने इति तत्र कानिचन वार्तिकानि अपि भवन्ति, तद्वयम् अनन्तरं पश्यामः। एतदस्ति तत्र सम्प्रदाने कारके चतुर्थी विभक्तिः भवति इति तत्र सूत्रार्थः। तत्र कानिचन उदाहरणानि तत्र दत्तानि सन्ति। उपाध्यायाय गां ददाति, माणवकाय भिक्षां ददाति। तत्र एतादृश उदाहरणानि सन्ति। सिद्धान्तकौमुद्यां तत्र विशेषतया किमपि दत्तं नास्ति। तत् सूत्रार्थः वृत्तिरेव, तत्र सूत्रमेव वृत्तिरिव अस्ति। कर्मणायमभिप्रैति स सम्प्रदानमिति। तेन कारणेन तत्र अधिकविवरणस्य आवश्यकता नास्ति। तत्र तस्मादेव साक्षात् उदाहरणम् उक्तमस्ति अत्र, विप्राय गां ददाति इति। तदुदाहरणं वयं जानीमः, वयं दृष्टवन्तः। तर्हि एवं चतुर्थी सम्प्रदाने इति सूत्रस्य सिद्धान्तकौमुद्याम् अथवा अन्यशास्त्रग्रन्थेषु काशिकायां तत्र वृत्तिविवरणम् एवम्। तर्हि अत्र पिता पुत्राय फलं ददाति इति वयं दृष्टवन्तः। तदनन्तरम् अग्रे गच्छामः। उत्तरं तस्मात् सम्प्रदानवाचकात् शब्दात् चतुर्थी सम्प्रदाने इति सूत्रेण चतुर्थी विभक्ति भवति इति। अग्रिमं पश्यतु, राजा युद्धाय सन्नह्यते इति अस्ति। राजा युद्धाय सिद्धः भवति, सन्नह्यते इति। अत्र एकं अत्र एकः विशेषः अस्ति। एतदेकं वार्तिकेण भवति। यदा अत्र कर्मणा सम्बद्धुं न इच्छति, अत्र युद्धमिति क्रिया अस्ति। तत्र राजा युद्धाय सन्नह्यते इति अस्ति। तत्र किमस्ति? क्रिययायम् अभिप्रैति स सम्प्रदानम् इति तत्र एकं वार्तिकमस्ति। क्रिययायम् अभिप्रैति स सम्प्रदानम् इति तत्र वार्तिकं। तस्य यदा कर्मणायम् अभिप्रैति, दानस्य कर्मणायम् अभिप्रैति इव क्रियाद्वारा कर्ता यद् लक्ष्यं करोति तर्हि तदपि सम्प्रदानं भवति। अर्थात् तत्र किं पश्यतु, समन्वयं पश्यामः वयं तत्र कथमस्ति इति। अकर्मकक्रियोद्देशमपि तत्र किं भवति? सम्प्रदानसंज्ञं स्यात् इति वार्तिकस्य अर्थः। तत्र क्रिया एव, तत्र कर्म एव नास्ति, अकर्मकक्रिया अस्ति। तत्र सन्नह्यते इति स्यात् इति। राजा युद्धाय सन्नह्यते, सिद्धता भवति। राज्ञः उद्देशं युद्धमस्ति, सः तदर्थं सिद्धतां करोति इत्यर्थः तस्य। राजा युद्धाय सन्नह्यते इत्यत्र किं भवति? तत्र अत्र किं सन्नहनमेव क्रिया, अर्थात् तस्य सिद्धता तयारी इत्यादि यत्किमपि अस्ति, सन्नहनमेव क्रिया अस्ति। तस्याः क्रियायाः तयारी सिद्धता अस्ति, तस्य सन्नहनमस्ति। तस्याः क्रियायाः उद्देशं युद्धमस्ति। अतः युद्धम् अत्र सम्प्रदानं। क्रियोद्देशं भवति, क्रियायाः उद्देशमस्ति, अतः युद्धं तत्र सम्प्रदानं भवति प्रकृतवार्तिकेन। क्रियया यम् अभिप्रेति
सा क्रिया अस्ति, तस्य सिद्धता, यदा तस्य आयुधानां तीक्ष्णतां करोति अथवा तादृशं यत्किमपि अस्ति तत्सर्वं वस्तुतः सन्नाहनम् इत्यत्र। तर्हि एषा क्रिया अस्ति। तस्याः क्रियायाः उद्देशः कः? तस्याः क्रियायाः उद्देशः युद्धमस्ति। तस्मात् युद्धं तत्र अभिप्रेति। युद्धम् अतः युद्धं सम्प्रदानं भवति प्रकृतवार्तिकेन। तस्मादेव क्रियया यम् अभिप्रेति इति उक्तम्। अत्र सन्नहनक्रिया अस्ति, अत्र कर्म नास्ति। कारणं तत्र एतद् वाक्यं तत्र अस्ति, सन्नह्यते इति अस्ति। सन्नह्यते इति यदस्ति तत्तु अकर्मकक्रिया अस्ति। अकर्मकक्रिया अस्ति इति कृत्वा तत्र किं भवति? कर्म नास्ति। तस्मात् यत्र कुतश्चित् क्रियया यमभिप्रेति तदपि सम्प्रदानं भवितुमर्हति इति तत्र एतस्य। तस्मात् सम्प्रदानभूतात् युद्धात् चतुर्थी संप्रदाने इति सूत्रेण तत्र चतुर्थी विभक्ति भवति। तत्र चतुर्थी विभक्ति भवति इति तस्य सूत्रस्य विवरणमस्ति। वार्तिकस्य विवरणमस्ति। एवं तद् वार्तिकमस्ति तत्। वयं पश्यामः। इदानीम् अग्रे गच्छामः। अग्रिमम् उदाहरणमस्ति। तर्हि एकैकं विषयम् इदानीम् अत्र प्रथमविषयः जातः कर्मणायमभिप्रैति तत्सम्प्रदानम् इति एकमस्ति। द्वितीयः विषयः वार्तिकं क्रिययायमभिप्रैति ससम्प्रदानम् इति द्वितीयः विषयः। अनन्तरं तृतीयः विषयः एतदस्ति। तत्र एकः नियमः अस्ति। तत्र पश्यतु, वाक्यं पश्यतु। बालकाय घण्टशर्करा रोचते इति अस्ति। घण्टशर्करा रोचते, बालकाय घण्टशर्करा रोचते इति अस्ति। तत्र क्रियापदमस्ति रोचते। रुच् धातु अस्ति तत्र। यदा रुच् धातु अनन्तरं तस्मिन् अर्थे वर्तमान अन्यधातवः तेषां प्रयोगे तत्र किं भवति? सम्प्रदानसंज्ञा भवति। रुच्यर्थानां धातूनां प्रयोगे प्रीयमाणः अर्थः सम्प्रदानं भवति। अर्थात् तत्र क्रियापदं भवति रुच्यर्थकशब्दः। अनन्तरं तत्र किं भवति? रुच्यर्थानां धातूनां प्रयोगे तत्र कस्मै रोचते? यस्मै कस्मै अपि रोचते। तत्र किमस्ति? तत्र यत्र प्रीतिः भवति, यस्मिन् प्रीतिः भवति तदेव तत्र उक्तं। प्रीयमाणः इत्युक्ते रुच्यर्थानां प्रीयमाणः इति सूत्रं। रुच्यर्थानां प्रीयमाणः इत्यत्र प्रीत्याश्रयः इत्यर्थः। प्रीयमाणः इत्युक्ते प्रीत्याश्रयः अथवा यः प्रसन्नः भवति सः व्यक्तिविशेषः इति प्रीयमाणः इत्यर्थः। अर्थात् रुच्यर्थकधातोः प्रयोगः, अनन्तरं तस्मिन् वाक्ये प्रीयमाणः यः भवति इत्युक्ते प्रीत्याश्रयः। प्रीत्याश्रयः इत्युक्ते तस्य इतोपि विवरणं कुर्मः चेत् किं वक्तुं शक्नुमः वयं? तत्र किं कः अर्थः? यः व्यक्तिः, यः व्यक्तिविशेषः प्रसन्नः भवति सः प्रीत्याश्रयः इत्युच्यते। प्रीयमाणः इत्यस्य प्रीत्याश्रयः इत्यर्थः। रैट्? तर्हि बालकाय घण्टशर्करा रोचते इति वाक्यमस्ति। तत्र घण्टशर्करया प्रीतिः कस्मिन् समुत्पन्ना? बालके समुत्पन्ना अस्ति। अत्र घण्टशर्करया प्रीतिः बालके समुत्पन्ना भवति। अतः प्रीत्याश्रयः बालः इति भवति। प्रीति अत्र यः प्रसन्नः भवति तादृशः व्यक्तिविशेषः नाम अत्र बालः व्यक्तिविशेषः। तत्र अत्र प्रीत्याश्रयः बालः। अतः सः बालः सम्प्रदानसंज्ञां प्राप्नोति इत्यर्थः। रोचतेश्च प्रयोगः कृतः। रोचतेश्च प्रयोगः कृतः कारणं रुचुधातोः प्रयोगः कृतः। अतः बालात् चतुर्थी संप्रदाने इति चतुर्थी विभक्ति भवति इत्यर्थः। तस्य रुच्यर्थानां प्रीयमाणः इति तत्र सूत्रमस्ति। सम्प्रदानसंज्ञाविधायकं सूत्रमस्ति। तत्र प्रथमाध्यायस्य चतुर्थपादे 33तमं सूत्रम् एतत्। रुच्यर्थानां प्रीयमाणः इति। एतत् किञ्चित् एतत् सम्प्रदानकारकविधौ एतत् बहु महत्त्वपूर्णं सूत्रमस्ति, महत्त्वपूर्णनियमः अस्ति।
तत्र पश्यामः, इतोपि तस्य किञ्चित् विवरणम् इतोपि दीयते। पश्यतु, इदानीम् अभिलषति, अभिलाषः इत्यपि अस्ति। अभिलषतेः, अभिलषते इत्यपि श्रुत्वा रोचते इव भासते। तर्हि अभिलषतेः रोचतेश्च अर्थभेदः अस्ति। तत्र अभिलषति इति भवति तस्य, अनन्तरं तत्र रोचते इत्यस्य च अर्थभेदः कीदृशः भवति इति तत्र प्रतिपादयति। प्रीति तदुक्तं, प्रीत्याश्रयः प्रीयमाणः, प्रीत्याश्रयकर्तृकः, किञ्चित् विषयकः, इच्छाविशेषः, अभिलाषः इति अस्ति। अभिलाषः नाम इच्छाविशेषः। तत्र कुत्र तत् कुत्र भवति? प्रीत्याश्रयकर्तृकः भवति। अर्थात् तत्र प्रीत्याश्रयः, यः प्रीयमाणः भवति सः कर्ता भवति, प्रीत्याश्रयकर्तृकः इति। यदा पश्यतु, तस्य किञ्चित् विषयकः इच्छाविशेषः, यः प्रसन्नः भवति तस्य प्राप्त्या सः प्रीत्याश्रयः, सः कर्ता भवति। अत्र किञ्चित् विषयकः इच्छाविषयः अभिलाषः। पश्यतु, अत्र यथा बालकः खण्डशर्कराम् अभिलषति इति वाक्यं। पश्यतु, तत्र भेदं पश्यतु। यदा बालकाय रोचते इत्यत्र भावः भिन्नः, बालकः खण्डशर्कराम् अभिलषति इत्यत्र भावः भिन्नः। एतयोः द्वयोः मध्ये भावभेदः अस्ति। अर्थात् प्रथमवाक्यं यदा बालकः खण्डशर्कराम् अभिलषति इत्यत्र इच्छाविशेषः अस्ति, अभिलाषः कस्मिंश्चित् विषयकः, तद् लड्डुविषये वा भवतु, जिलेबी विषये वा भवतु, किञ्चित् विषयकः इच्छाविशेषः। तर्हि तस्य कर्ता इच्छाविशेषस्य प्रीत्याश्रयकर्तृकः भवति, प्रीयमाणः भवति। तस्मात् तत्र बालकः खण्डशर्कराम् अभिलषति इति कर्तृत्वं भवति। तत्र कर्तृत्वं भवति, तस्य प्रीत्याश्रयस्य कर्तृत्वमस्ति, कर्तृत्वमस्ति, परन्तु अभिलषति इति क्रियापदेन कर्ता अभिहितः, तस्मात् तत्र पुनः बालकः इति तत्र प्रथमा विभक्ति। यथा बालकः खण्डशर्कराम् अभिलषति इत्यत्र प्रीत्याश्रयकर्तृकः, किञ्चित् विषयकः इच्छाविशेषः तत्र अस्ति, अभिलषति। तत्र बालकस्य चतुर्थी विभक्ति सम्प्रदानसंज्ञा न भवति। खण्डशर्करया समुत्पद्यमाना प्रीतिः बाले अस्ति इति तस्य अर्थः। अतः प्रीत्याश्रयः बालः, स एव अस्मिन् वाक्ये कर्ता। प्रीत्याश्रयः बालः भवति, तस्मात् अस्मिन् वाक्ये कर्ता। अतः तस्य सम्प्रदानसंज्ञा न भवति, चतुर्थी अपि न भवति अभिलषति इत्यत्र। परन्तु अपरत्र किं भवति? प्रीत्याश्रयापेक्षया यद् अन्यत् तत् कर्तृकाभिलाषः, रुचिः। तत्र रुचिः इति भिन्ना। अत्र किं भवति? तत्र प्रीत्याश्रयापेक्षया यदन्यत्, प्रीत्याश्रयः न, प्रीत्याश्रयात् किञ्चित् अन्यत्, तत् कर्तृकाभिलाषः इति अस्ति। तत्र पश्यामः, विवरणं पश्यामः। बालकाय घण्टशर्करा रोचते इति वाक्ये प्रीत्याश्रयः बालः, प्रीत्याश्रयः बालः अस्ति। तत्र किमस्ति? तदपेक्षया अन्यत् घण्टशर्करा, अर्थात् किमस्ति? बाल अपेक्षया अन्यदस्ति घण्टशर्करा, तदपेक्षया घण्टशर्करा अस्ति। तर्हि अस्मिन् वाक्ये किं भवति? घण्टशर्करा एव अस्मिन् वाक्ये कर्त्री भवति, न तु बालः। तत्र एवमस्ति, रोचते इति कारणेन। कारणम् अत्र प्रीत्याश्रयः बालः, तदपेक्षया अन्यत् घण्टशर्करा। तदेव पूर्वमुक्तं, प्रीत्याश्रयापेक्षया यदन्यत् तत्कर्तृकः अभिलाषः। तत्र एवं भवति रुचिः इत्यत्र, तदपेक्षया अन्यत् घण्टशर्करा, घण्टशर्करा एव अस्मिन् वाक्ये कर्त्री, न तु बालः। अतः प्रीत्याश्रयस्य सम्प्रदानसंज्ञा इति अस्ति। ततः चतुर्थी। एवं च अभिलषतेः प्रयोगे, तत्र अभिलषतेः प्रयोगे प्रीत्याश्रयः एव कर्ता भवति,
रोचतेः प्रयोगे प्रीत्याश्रयः कर्ता न भवति, किन्तु अन्यः एव कर्ता भवति इति अभिलाषः अभिलषति अनन्तरं रोचते इत्यनयोर्मध्ये भेदः अस्ति। अत्र अस्मिन् वाक्ये तु खण्डशर्करा एव कर्त्री भवति, कर्त्री भवति, बालः न भवति। पूर्वतनवाक्ये अभिलाषः भवति चेत् पुनरेकवारं पश्यतु, एतयोः द्वयोः रुचिः नाम प्रीत्याश्रयापेक्षया यदन्यत् तत्कर्तृकाभिलाषः रुचिः। अपरं तु किं भवति, तत्र एतस्य अर्थः किमस्ति, एकक्षणम्, अभिलाषस्य पश्यतु, प्रीत्याश्रयपूर्वकः किञ्चित् विषयकः इच्छाविशेषः अभिलाषः इति एतयोर्द्वयोर्मध्ये तत्र भावार्थे भेदः अस्ति इति अस्माभिः अवगन्तव्यमस्ति। तावदेव तत्र तस्मिन् विषये वक्तव्यमस्ति। इदानीं तत् कृत्वा वयम् अग्रे यदा रुच्यर्थानां प्रीयमाणः इति तत्र विषयः। तदनन्तरम् अग्रिमः विषयः अस्ति, तत्र एकं वाक्यं पश्यतु, बालिका पुष्पेभ्यः स्पृहयति इति एकं वाक्यमस्ति। बालिका पुष्पेभ्यः स्पृहयति इति वाक्यं। तत्र किमस्ति, बालिका पुष्पेभ्यः स्पृहयति इत्यत्र एकः नियमः, स्पृहेरीप्सितः इति एकः नियमः अस्ति। यदा स्पृहयति, स्पृह धातु, स्पृह धातोः प्रयोगः भवति यत्, तत्र किमस्ति, यदा वयं पश्यामः तत्र यदा यदा तत्र उदाहरणे स्पृह इति इच्छा इत्यर्थे स्पृह धातोः प्रयोगः भवति। यदा गणपाठं पश्यामः, गणपाठे अस्ति कः धातुः, गणपाठः न, धातुपाठं पश्यामः। स्पृह इति अस्ति, तत्र पश्यामः धातुः अस्ति एतत् पश्यतु, अत्र भवति स्पृह धातु, भवन्तः द्रष्टुं शक्नुवन्ति, स्पृह ईप्सायाम् इति धातुः अस्ति। पश्यतु, स्पृहयति इत्यपि रूपमस्ति तस्य, स्पृहयते इत्यपि रूपमस्ति, चुरादिगणे भवति अन्तिमगणे। स्पृहयति, स्पृहयतः, स्पृहयन्ति इति तत्र धातुः भवति, ईप्सार्थे भवति। अत्र धातुः भवति ईप्सार्थे भवति। तर्हि अत्र पश्यतु, एतस्य प्रयोगः अस्ति अत्र। तर्हि स्पृहतेः प्रयोगे इष्टः सम्प्रदानं स्यात्। यदा क्रियापदं स्पृह धातु भवति, स्पृहयति भवति, तर्हि ईप्सा अस्ति खलु, स्पृहयति इत्यस्य अर्थः तु ईप्सा अस्ति। ईप्सा अस्ति इति कृत्वा तत्र स्पृहयतेः प्रयोगे किं भवति, तत्र इष्टः सम्प्रदानं भवति। अर्थात् तत्र कस्मिन् विषये ईप्सा अस्ति अथवा इष्टं साधनं यदस्ति तत् सम्प्रदानं भवति इत्यर्थः। स्पृहयतेः प्रयोगे इष्टः सम्प्रदानं स्यात्। यदा ईप्सितस्य सम्प्रदानसंज्ञा अस्ति, अर्थात् स्पृहेः ईप्सितः इति, स्पृह धातोः प्रयोगे, स्पृहयतेः प्रयोगे इष्टः सम्प्रदानं स्यात्। भवन्तः जानन्तु, ईप्सिततमस्य तु कर्मसंज्ञां वयं कृतवन्तः। कर्तुः ईप्सिततमं कर्म इति वयं पूर्वं पठितवन्तः। अत्र केवलम् ईप्सित इति अस्ति। स्पृहयतेः प्रयोगे इष्टः सम्प्रदानं स्यात्। बालिका पुष्पेभ्यः स्पृहयति इति वाक्यं। बालिका पुष्पेभ्यः स्पृहयति। अत्र किमस्ति, स्पृहयतेः प्रयोगः अस्ति। स्पृहयति इति क्रियापदस्य प्रयोगः अस्ति। तत्र किम् ईप्सितमस्ति, तत्र पुष्पाणि, तस्मात् पुष्पाणि च इष्टानि। अतः पुष्पाणाम् अत्र सम्प्रदानसंज्ञा भवति। ततः चतुर्थी विभक्ति
चतुर्थी सम्प्रदानम् इति सूत्रेण तत्र भवति, चतुर्थी विभक्ति भवति। तर्हि पश्यतु, पालिका, पालिका कर्त्री, स्पृहयति इति क्रिया, स्पृहयति इत्यस्य अर्थः अस्ति ईप्सा, इष्टः। अत्र इष्टस्य विषयः नाम पुष्पाणि, तस्मात् पुष्पाणि इष्टानि, तस्मात् ततः सम्प्रदानसंज्ञा भवति स्पृहयति इत्यस्य प्रयोगे विशेषनियमः, तस्मात् तत्र चतुर्थी विभक्ति भवति। बालिका पुष्पेभ्यः स्पृहयति, पुष्पस्य स्थाने अन्यत् किमपि अस्ति तर्हि तद्भवति, तत्र यदस्ति तद्भवति। तत्र महत्त्वपूर्णः विषयः नाम इदं विज्ञेयं। तत्र किं विज्ञेयमस्ति? केवलम् इष्टत्वे सम्प्रदानसंज्ञा भवति, तदा पुष्पेभ्यः स्पृहयति इति प्रयोगः भवति। यदि इष्टतमः भवति, इष्टतमः यदि भवति तर्हि तत्र किमस्ति? तत्र तु सम्प्रदानसंज्ञा न भवति। इष्टतमत्वे सम्प्रदानसंज्ञा न भवति, कर्मसंज्ञैव भवति। वयं जानीमः, कर्तुः यदि ईप्सिततमत्वमस्ति, ईप्सिततमत्वमस्ति, तत्र तु किं न भवति? तत्र सम्प्रदानं न भवति, तत्र कर्मसंज्ञा भवति। कर्तुः ईप्सिततमं कर्म इति वयं जानीमः। तत्र तु प्रयोगे पुष्पाणि स्पृहयति इत्यपि प्रयोगः सम्भवति, उभयतापि प्रयोगः भवति। तत्र विवक्षातः कारकाणि भवन्ति इति प्रमाणं। यदा वक्ता अस्ति तस्य इच्छा, यदि सः तत्र ईप्सितमित्येव इच्छति तर्हि पुष्पाणि पुष्पेभ्यः स्पृहयति इति प्रयोगः भवति। यदि वक्ता इच्छति न, एतस्य ईप्सिततमत्वमस्ति, ईप्सिततमत्वमस्ति, इष्टतमत्वम् अत्र विवक्षा अस्ति, तर्हि तत्र कर्मसंज्ञा भवति, द्वितीया विभक्ति भवति। तस्मादेव वारं वारं कारकप्रकरणे इदं वाक्यं स्मर्तव्यं, विवक्षातः कारकाणि भवन्ति। कारण वाक्योच्चारणे कीदृशः भावः इति वक्ता एव निश्चिनोति खलु, श्रोता न। यदा मम मम कः भावः मया करणीयः, सर्वदा वदामि, सर्वं आरम्भदिनतः वदामि, कारकप्रकरणं नाम वाक्यशास्त्रं। कारकप्रकरणस्य उद्देशः एव वाक्यनिर्माणमस्ति खलु। तर्हि कथं वाक्यानां रचना करणीया इति कारकप्रकरणे वदति, कारकप्रकरणस्य विषयः। तस्मादेव तत्र व्याकरणशास्त्रे अत्यन्तं महत्त्वपूर्णभागः अस्ति कारकप्रकरणमिति। अन्यत् सर्वं सरलं, कारणं तत् सर्वं खण्डशः अस्ति। तत्र किमस्ति? एकसमासः भवतु अथवा एककृदन्तशब्दः भवतु, एक तद्धितशब्दः भवतु, तत्सर्वं खण्डशः भवति, एकैकपदविवरणमस्ति। वाक्यविवरणं नाम कारकप्रकरणमस्ति। तद्विहाय तु वाक्यप्रयोगं कर्तुं वयं न शक्नुमः कदापि इति तस्य रहस्यमेतत्। तर्हि तत्र किमस्ति? तत्र वक्तुः इच्छा, वक्ता यदि इच्छति, मम अस्मिन् सन्दर्भे केवलम् ईप्सार्थः एव अस्ति, इष्टः एव अर्थः अस्ति, तर्हि अत्र पञ्चमी भवति, चतुर्थी भवति। यदि कर्ता, यदि विवक्षा वक्तुः इच्छा भवति, न अत्र अत्र किमस्ति? अत्र ईप्सिततम इति मम विवक्षा अस्ति चेत् तत्र कर्मसंज्ञा भवति, पुष्पाणि स्पृहयति इति भवति। एवं तत्र उभयदापि तत्र विवरणानि भवितुम् अर्हन्ति। तर्हि एतद् द्वितीयः विषयः। तर्हि आहत्य इदानीं वयं दृष्टवन्तः सम्प्रदानविधायकविषयाः किं किमस्ति। तत्र प्रथमं तु कर्मणायम् अभिप्रैति स सम्प्रदानम् इति दृष्टमस्माभिः। तदनन्तरं वार्तिकं क्रिययायम् अभिप्रैति सोऽपि सम्प्रदानम् इति तदपि अस्माभिः दृष्टं। तदनन्तरं रुच्यर्थानां प्रीयमाणः इति सम्प्रदानं, तदनन्तरं स्पृहेतेः प्रयोगे इष्टः सम्प्रदानम् इति एतत् चतुर्थं विवरणं। तदनन्तरम् इदानीं कानिचन वाक्यानि सन्ति, भवन्तः पश्यन्तु। तत्र कानिचन वाक्यानि तत्र दत्तानि सन्ति। कंसः कृष्णाय क्रुध्यति इति एकं वाक्यं। द्रोणादयः अभिमन्यवे द्रुह्यन्ति इति द्वितीयं वाक्यं। कर्णः अर्जुनाय ईर्ष्यति इति अपरं वाक्यं। मन्दमतिः बुद्धिमते असूयति इति एकं वाक्यं। मुद्रणदोषः।
भवन्तः तत्र इदानीं कर्तुं मम कीबोर्ड् तत्र किमस्ति बुद्धिमते इति आवश्यकमस्ति तत्र भू नागतम् एकक्षणं करिष्यामि आगतम् एवं पठनीयमस्ति मुद्रणदोषः जातः पश्यामः कर्णः अर्जुनाय ईर्ष्यति मन्तमतिः बुद्धिमते असूयति इति अस्ति तत्र पश्यतु कश्चन नियमः अस्ति तत्र यं प्रति कोपः भवति यस्य उपरि कोपः भवति तत्र केषां तत्र प्रयोगे क्रुधार्थकधातूनां क्रुध द्रुह ईर्ष्या असूयार्थानाम् इति तत्र अत्रापि द्रुह इति अस्ति तत्र क्रुधद्रुह ईर्ष्य असूयार्थानां यं प्रति कोपः इति तत्र वार्तिकमस्ति सूत्रमस्ति तत्र के शब्दाः क्रुध द्रुह ईर्ष्या असूय एतत् सर्वं कोपप्रभवाः भवन्ति कोपेन उत्पद्यन्ते एते सर्वे विकाराः क्रोधः वा भवतु द्रुहः वा भवतु ईर्ष्या वा भवतु अथवा असूया वा भवतु तत्र अर्थः अपि दत्तः एतेषां क्रोधः नाम अमर्षः द्रोहः नाम अपकारः किञ्चित् विपरीतं करोति इति ईर्ष्या इति असहनम् अक्षमा असूया नाम किमस्ति गुणेषु दोषारोपः ईर्ष्या अक्षमा अस्ति असहनमस्ति कुत्रचित् अनवधानं भवति यदा ईर्ष्यायाः अर्थः अस्ति तत्र किम् अक्षमा इति अस्ति अनन्तरम् असूया इत्यस्य अर्थः अस्ति गुणेषु दोषाविष्करणम् इति तस्य अर्थः एवं चतुर्षु विषयेषु तत्र सिद्धान्तकौमुद्याम् इदं सूत्रमस्ति वयं द्रष्टुं शक्नुमः किमस्ति क्रुध द्रुह ईर्ष्य एकक्षणं पश्यतु क्रुधद्रुह ईर्ष्य असूयार्थानां यं प्रति कोपः इति तत्र सूत्रमस्ति तत्र क्रुध द्रुह ईर्ष्य असूया एतेषु अर्थेषु क्रियापदानि भवन्ति तेषां प्रयोगे तत्र क्रुध्यति द्रुह्यति असूयति इत्यादि इत्यादि तत्र शब्दाः भवन्ति एतेषां प्रयोगे तत्र अमर्षः क्रोधः अपकारः द्रोहः अक्षमा ईर्ष्या गुणेषु दोषाविष्करणम् असूया अरे कस्यचित् उत्तमगुणाः भवन्ति तर्हि असूयया किं भवति न एतत् सर्वं सम्यक् नास्ति इत्यादि असूयाम् अनुभवन्ति तर्हि तदेव वस्तुतः गुणेषु दोषाविष्करणमिति असूया इति शब्दस्य विवरणं नाम अन्यस्य गुणेषु अस्माकम् अन्तः किञ्चित् किर्किर् भवति यथा अन्यस्य किमपि उत्तमं भवति चेत् अस्माकम् अन्तः किञ्चित् ज्वलति तद् वस्तुतः असूया इति गुणेषु दोषाविष्करणम् इति असूया तत्र एव तर्हि क्रुधाद्यर्थानां प्रयोगे यं प्रतिकोपः तत्कारकं कर्मसप्तम्यं स्यात् इति अस्ति तत्र एतेषां पश्यतु तदेव सिद्धान्तकौमुद्यामपि पश्यतु कृताद्यर्थानां प्रयोगे यं प्रतिकोपः सः उक्तसप्तम्यः स्यात् इत्युक्ते सम्प्रदानसप्तम्यः स्यात् तत्र यः कोपस्य पात्रं भवति तर्हि सः भवति सर्वत्र न भवति कोपस्य यः पात्रं भवति तत्र तस्मात् सम्प्रदानसप्तम्या भवति इति तत्र पश्यामः कानिचन उदाहरणानि तत्र इदानीं वयम् अत्र पश्यामः क्रुधाद्यर्थानां यं प्रतिकोपः तत् सम्प्रदानं स्यात् सम्प्रदानसप्तम्यः स्यात् इति अस्ति कोपस्य पात्रं क्रुध्यति द्रुह्यति ईर्ष्यति असूयति इत्येतेषां केवलम् एतेषाम् इति न अर्थनिबन्धना संज्ञा तत्पर्यायाणां च तेषां पर्यायवाचकशब्दानां च यदा क्रुध्यति इति केवलम् एकपदस्य न तस्य स्थाने अपरं पदं तस्मिन् अर्थे चेत् तस्य प्रयोगे अपि तत्पर्यायाणां च प्रयोगे यं प्रति कोपः
यं प्रति कोपः भवति तस्मात् किं भवति सम्प्रदानसंज्ञा भवति इत्यर्थः। सम्प्रदानसंज्ञा भवति इति एतस्य आशयः। तर्हि पश्यतु सम्प्रदानसंज्ञा एवं भवति। तत्र उदाहरणं वयम् अग्रे पश्यामः इदानीं। यदा एतानि उदाहरणानि तत्र पूर्वमेव उक्तमस्ति तस्य विवरणं पश्यामः। अत्र पश्यतु, कंसः कृष्णाय क्रुध्यति इति वाक्यमस्ति। कंसः कृष्णाय क्रुध्यति इति एकं वाक्यं। तत्र एवं भवति खलु। अस्तु नाम क्रुध्यति इति अस्ति, तत्र किञ्चित् मुद्रणदोषः अस्ति। अहम् इदानीं समयं न नाशयामि तस्मिन् विषये। अत्र कृष्णं प्रति कंसस्य किं भवति, कोपः। कृष्णं प्रति कंसस्य कोपः अस्ति, अतः कृष्णः अत्र सम्प्रदानं, ततः चतुर्थी भवति। तत्र द्वितीयं वाक्यं पश्यतु, द्रोणादयः अभिमन्यवे दुह्यन्ति। अत्र अभिमन्युं प्रति द्रोणादीनां कोपः अस्ति, अतः अभिमन्युः अत्र सम्प्रदानं, ततः चतुर्थी विभक्ति। तृतीयम् उदाहरणं पश्यामः। कर्णः अर्जुनाय ईर्ष्यति। कर्णः अर्जुनाय ईर्ष्यति इत्यत्र अत्र अर्जुनं प्रति कर्णस्य कोपः अस्ति, अस्मात् अतः अर्जुनः सम्प्रदानं, ततश्च चतुर्थी विभक्ति। अनन्तरम् अन्तिममस्ति, मन्तमतिः बुद्धिमते असूयति। तत्रापि एवमेव अस्ति। तत्र कथं भवति, मन्तमतिः बुद्धिमते असूयति इति अत्र बुद्धिमन्तं प्रति किं भवति, बुद्धिमन्तं प्रति मन्तमतेः कोपः अस्ति, अतः बुद्धिमान् अत्र अत्र सम्प्रदानं भवति। तर्हि बुद्धिमन्तं प्रति मन्तमतेः कोपः, बुद्धिमान् सम्प्रदानं भवति। एवं ततः चतुर्थी विभक्ति भवति। यदा एवमस्ति तस्मिन् सन्दर्भे एतत् सूत्रमस्ति, यदा क्रुद्ध द्रुह ईर्ष्य असूयार्थानां यं प्रति कोपः इति तस्य सूत्रं, तस्य नियमः। तदनन्तरं तत्रापि एवमस्ति, यदि कोपः तस्य उपरि नास्ति, यदि एते सर्वे वस्तुतः कोपप्रभवाः भवन्ति द्रोहादयः, तर्हि एकः विषयः अस्ति तत्र, तद् एवमस्ति, यदि किं वदामः वयं, यदि कोपस्य पात्रं प्रति कोपः न, कोपः अन्यत्र, परन्तु तत् कोपम् अन्यस्मिन् दर्शयति, तर्हि तत्र किं भवति, तत्र चतुर्थी विभक्ति सम्प्रदानसंज्ञा तु न भवति। यदा उदाहरणाय, यदा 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 गृहे अस्ति, यदा एकः पतिः अस्ति, एका पत्नी अस्ति, स पतिः पत्न्याः उपरि बहु कुपितः, केनापि प्रकारेण तयोः मध्ये कलहः जातः। तर्हि पत्न्याः महान् कोपः जातः, कस्य उपरि, पत्युः उपरि। परन्तु सा पत्नीं किमपि कर्तुं न शक्नोति इति कारणेन पार्श्वे पुत्रः तिष्ठति स्म, तस्मै एकं दत्तवती चपेटां। किमर्थम् इत्युक्ते तस्य मूलतः कोपः कस्य उपरि अस्ति, मूलतः कोपः अस्ति पत्युः उपरि, परन्तु तस्मै किमपि कर्तुं न शक्नोति इति पत्नी किञ्चित् किं, तन्मध्ये एषः बालकः किमपि पृष्ट्वा आगतवान् स्यात्, माता अम्बे किमपि उक्त्वा, तस्याः पूर्णकोपः सा तस्मै एकं दत्तवती, पुत्राय। तर्हि वस्तुतः अत्र कोपस्य पात्रं पुत्रः वा पतिः वा इति विषयः, पुत्रः अस्ति खलु। तर्हि अत्र माता पुत्राय क्रुध्यति इति प्रयोगः सम्यक् नास्ति, माता पुत्राय क्रुध्यति इति प्रयोगः सम्यक् नास्ति। किमर्थं, सः कोपस्य पात्रमेव नास्ति। कोपस्य पात्रं तु कः अस्ति, तत्र पतिः अस्ति। तर्हि तत्र चतुर्थी विभक्ति न भवति, तत्र सम्प्रदानसंज्ञा न भवति, तत्र तु द्वितीया भवति। अर्थात् पुत्रं क्रुध्यति इति प्रयोगः भवति, अर्थात् माता पुत्रं क्रुध्यति इति प्रयोगः भवति। किमर्थं, तत्र सः बालकः पुत्रः, तस्य यं प्रति कोपः, तत्रैव सम्प्रदानसंज्ञा भवति।
यदि अन्यत्र कोपः अन्यत्र दर्शयति चेत् तत्र न भवति। रियलि यत्र कोपः भवति तत्र भवति एतत् इति यं प्रति कोपः इति आचार्य अन्यथा साक्षात् वक्तुं शक्नोति स्म न। कृत, द्रुह, ईर्ष्या, असूया एतेषां प्रयोगे तत्र किं भवति, चतुर्थी विभक्ति भवति इति वक्तुं शक्यते स्म। आचार्यः विशेषतया तत्र यं प्रति कोपः इति किमर्थं? तत्र एतदेव तस्मात् वाक्ये विभक्तिं दृष्ट्वा वयम् अवगन्तुं शक्नुमः कि अत्र अत्र कस्य उपरि कोपः भवति इति। यदा माता पुत्रं क्रुध्यति इत्युक्ते तत्र स्पष्टमस्ति, तत्र कोपस्य पात्रं सः बालकः नास्ति, तत्र अन्यः कोऽपि अस्ति। तत्पतिरेव वा श्वश्रु वा भवतु, यदा उभयत्रापि भवितुमर्हति। तर्हि यदा कदाचित् श्वश्रोः उपरि अपि कोपः भवति तर्हि एकम् एतस्मै दत्तमिति भवति। एनिवे तत्र विषयः एषः अस्ति, यत्र कोपः कोपस्य पात्रं, यं प्रति कोपः तस्य उपरि तत्रैव तत्र चतुर्थी विभक्ति भवति, अन्यत्र न भवति इति मम कथनस्य आशयः। तस्मादेव सूत्रे यं प्रति कोपः इति पदस्य प्रयोगः कृतः। अग्रे गच्छामः। अत्र अत्र पश्यतु, एकः प्रयोगः अस्ति। तत्र बालः ग्रामाय गच्छति इति एकः प्रयोगः। तत्र किमस्ति इत्युक्ते गत्यर्थकर्मणि द्वितीया चतुर्थ्यौ चेष्टायाम् अनध्वनि इति तत्र एकं सूत्रमस्ति। गत्यर्थकर्म भवति अत्र। गत्यर्थककर्मणि द्वितीया चतुर्थ्यौ चेष्टायाम् अनध्वनि इति तत्र एवमस्ति। तत्र किम् अस्ति इति वयं पश्यामः। अध्वभिन्ने अनध्वनि इति उक्तम्। अनध्वनि इति मार्गवाचकः द्वा, अनध्वनि इत्युक्ते अध्वभिन्ने मार्गभिन्ने गत्यर्थानां कर्मणि एते स्तः तत्र चेष्टायाम्। एते स्तः इत्युक्ते द्वितीया चतुर्थी च इति एते स्तः चेष्टायां। चेष्टायाम् इति शरीरस्पन्दरूपगमनक्रियायाम् इत्यर्थः। तत्र एवमस्ति, गत्यर्थकधातूनां प्रयोगः यत्र भवति यस्मिन् वाक्ये भवति। अत्र गच्छति इति पश्यतु, गमधातु, गत्यर्थकधातोः प्रयोगः। गत्यर्थकधातूनां प्रयोगे तत्र किं भवति, तत्र कर्मणि चतुर्थी अपि भवितुमर्हति, द्वितीया अपि भवितुमर्हति। तस्मादेव ग्रामाय गच्छति इति प्रयोगः अपि शुद्धः, ग्रामं गच्छति इति प्रयोगः अपि शुद्धः। ग्रामाय गच्छति इति वक्तुं शक्यते। तत्र वयं जानीमः गत्यर्थककर्मणि द्वितीया तु भवत्येव। तर्हि अत्र शरीरस्पन्दरूपगमनक्रियायां गम्यमानायाम् इति अर्थात् सः इदानीं गच्छन् अस्ति, तस्य शरीरक्रिया तत्र भवति। शरीरस्पन्दरूपगमनक्रियायां गम्यमानायां कथं भवति, गच्छति इति प्रयोगः। किन्तु गन्त्रा अधिष्ठितः मार्गः, गन्त्रा अधिष्ठितः मार्गः यदि कर्म भवति तदा चतुर्थी न भवति इति तात्पर्यम्। तत्र ग्रामं गच्छति इत्यर्थे इत्येव भवति। तत्र गन्त्रा अधिष्ठितः मार्गः अर्थात् गन्ता अस्ति एकः, सः कस्मिंश्चित् मार्गे अस्ति, तत् सः मार्गः कर्म भवति चेत् तत्र किं न भवति, तत्र तत्र चतुर्थी विभक्ति न भवति, तत्र न भवति इति तात्पर्यम्। अत्र ग्रामः कर्ता, अत्र ग्रामः कर्म, ततः चतुर्थी विभक्ति भवति। द्वितीयायाः तत्र एवमस्ति, अपि अनेनैव विधानात् प्रवर्तते, तदा वाक्यं ग्रामं गच्छति इत्यपि भवति। अर्थात् तत्र शरीरक्रिया भवति, यत्र शरीरक्रिया भवति तत्रैव एतद् भवति। यदि मनसा व्रजति, मनसा इत्यादि, यदा मनसापि गन्तुं शक्नुमः न, मनसापि गन्तुं शक्नुमः, परन्तु तत्र तु शरीरक्रिया नास्ति। यदा यदा भवन्तः जानन्तु, तत्र एकं प्रत्युदाहरणम् अत्र पश्यतु, अहं दर्शयामि। पश्यतु, भक्तः मनसा हरिं व्रजति, भक्तः मनसा हरिं व्रजति, व्रजति इत्यपि गत्यर्थकधातुः अस्ति।
गत्यर्थकधातुः अस्ति, परन्तु भक्तः कथं व्रजति? भक्तः मनसा व्रजति। मनसा व्रजने तत्र किं नास्ति? शरीरस्पन्दः नास्ति, तत्र शरीरचलनं नास्ति। व्रजति इत्यत्र मनसा हरिं व्रजति इत्यत्र किं नास्ति? शरीरस्पन्दः नास्ति, अर्थात् शरीरस्पन्दरूपगमनक्रिया नास्ति, अत्र गत्यर्थकत्वं नास्ति। तस्मात् अत्र किं भवति? भक्तः हरिं मनसा प्राप्नोति इति वाक्यस्य अर्थः। अत्र यद्यपि गमनार्थः अस्ति, तथापि एतत् गमनं पादादिस्पन्दरूपं न, पादादिस्पन्दरूपं न। तस्मात् किमस्ति? ग्रामाय गच्छति इत्यादौ तु पादादिस्पन्दनरूपं गमनमस्ति। स्पन्दनरूपे गमने एव चतुर्थी भवति। यत्र स्पन्दनं नास्ति तत्र तु चतुर्थी विभक्ति न भवति इति तत्र अस्ति। पश्यतु, चेष्टायाम् इत्युक्तं चेष्टा शरीरस्पन्दः इति तस्य आशयः। द्वितीयं तु चतुर्थी विभक्ति न भवति इति एतदुक्तम् अस्माभिः। एकक्षणम् अहं पूर्वतन स्लैड् दर्शयामि, तस्य उदाहरणं वयं पश्यामः। गन्त्र अधिष्ठितः मार्गः, गन्त्र अधिष्ठितः मार्गः यदि कर्म भवति तदा चतुर्थी न इति मया उक्तं। पश्यतु, अत्र लिखितं गन्त्र अधिष्ठितः मार्गः यदि कर्म भवति तदा चतुर्थी न भवति इति तस्य उदाहरणम् एतत्। तस्य उदाहरणेन एतद् वयं पश्यामः। किमस्ति तत्र? पश्यतु, शिशुः पन्थानं गच्छति। पश्यतु, शिशुः पन्थानं गच्छति, तत्र किमस्ति? पन्थानं गच्छति, तत्र अध्ववाजी शब्दः अस्ति। तत्र मार्गः, तत्र मार्गवाजी शब्दः, अत्र कर्म। शिशुः गच्छति, कुत्र गच्छति? पन्थानं गच्छति। पन्थानम् इत्युक्ते कः अर्थः? मार्गः अस्ति, अध्ववाची अस्ति। यत्र अध्ववाजी शब्दः कर्म भवति तत्र किं न भवति? तत्र एतस्य चतुर्थी विभक्ति न भवति। तस्मात् शिशुः ग्रामं गच्छति, ग्रामाय गच्छति इति प्रयोगः शुद्धः। शिशुः ग्रामं गच्छति इत्येव वक्तव्यं भवति। अगर पन्थानं गच्छति इत्येव भवितव्यं, तत्र तस्य चतुर्थी विभक्ति तु भवितुं नार्हति। तत्र पन्थानम् इति भवति, तत्र एवमस्ति। तर्हि अत्र पश्यतु, अत्र पन्थाः इति नाम मार्गः भवति। तत्र पश्यतु, अत्र अतः पथः तत्तात्पर्यात् वा चतुर्थी न भवति। तत्पर्यायात्, क्षम्यतां, पथः तत्पर्यायात् वा चतुर्थी न भवति। अतः एव सूत्रे अनध्वनि इति तत्र उक्तमस्ति। अनध्वनि इति प्रयोगः तस्मात् कृतः अस्ति। तत्र बन्धाः इति शब्दात् तत्र चतुर्थी विभक्ति तु तत्र न भवति इति तस्य कथनस्य आशयः। एवं तत्र किं सूत्रमस्ति? गत्यर्थकर्मणि द्वितीया चतुर्थ्यौ चेष्टायाम् अनध्वनि इति कश्चन नियमः। तदनुसारेण तत्र ग्रामाय गच्छति इति प्रयोगः अपि शुद्धः, ग्रामं गच्छति इति प्रयोगः शुद्धः। मार्गवाची शब्दः भवति चेत् तत्र न भवति। तस्य एतत् शिशुः पन्थानं गच्छति इति तत्र भवति। अत्र पन्थाः मार्गः भवति। अनन्तरं द्वितीयं तु शरीरस्पन्दः यत्र न भवति तत्रापि चतुर्थी विभक्तिः न भवति। यदा उदाहरणाय भक्तः मनसा हरिं व्रजति इत्यत्र। एवमेव एतस्य कारकतृतीया कारकचतुर्थी इति विषयः अत्र सम्पन्नः। अग्रिमे वर्गे वयम् उपपदचतुर्थी विषयं प्रति वयं चिन्तनं कुर्मः। एतावदस्ति कारकचतुर्थी। अस्तु, शान्तिमन्त्रेण समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।